ॐ श्रीगुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ षोडशं दशकम् नरनारायणावतारवर्णनम् दक्षयागवर्णनं च। दक्षो विरिञ्चितनयोऽथ मनोस्तनूजाम् लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वधान् च स्वाहां हविर्भुजि सतीन् गिरिशेत्वदंशे। मूर्तिर्हि धर्मगृहिणी शुशुवे भवन्तम् नारायणं नरसखं महितानुभावम्। यज्जन्मनि प्रमुदिताः कृततुर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुवुः सुरौघाः। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककण्टकममुन्यहतां सलीलम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः। चक्रोऽथ ते समतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारम्। कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा। भीत्यालमङ्गजवसन्तसुराङ्गनाः नावः मन्मानसं त्विह जुषुध्वमिति ब्रुवाणः। त्वविस्मयेन परितस्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षीः। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः। दत्तान् त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्विषीताम्। दृष्टोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्शात्। एवं रमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव। दक्षस्तु धातुरतिलालनया रजोन्धः नाट्यादृतस्त्वयि च कष्टमशान्तिरासीत्। येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुताव्यमानीत्। क्रुद्धेशमर्दितमखः स तु क्रुद्धशीर्षः देवप्रसादितहरादर्थलब्धजीवः। त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयज्ञवर्णनान् षोडशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तदशं दशकं ध्रुवचरितवर्णनम्। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नत रामभीष्टा। अन्यासु नेतिरिति भर्तुरनादृता सा
त्वामेव नित्यमगतिः शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत् तपोबलनिरुच्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत्करुणार्द्रचेताः त्वद्रूपचित्रसन्निलीनमतेः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितं दृग्भ्यान्निमग्नमिव रूपरसायनेते तुष्टुषमाणमवगम्य कपोलदेशे संस्पृष्टवानसिदरेण तथादरेण तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भवस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्योचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमातृतराज्य भारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्न हृदया दादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीत विमानयातः मात्रा समं ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वं पातालयाधिपनिरुन्धि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टादशं दशकं पृथुचरितवर्णनं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नाम तद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमनावनं गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराद्वैरूपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव संशन् भूचक्रे तव यजनान्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ जलभदशामनायिवेनः तन्नाशात्खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे
त्यक्ताघे परिमथिता दथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथिरिति तापसोपदिष्टैः सूताद्यैः परिणुतभाविभूरिवीर्यः वेनार्त्या कबलितसम्पदन् धरित्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनूमा दूदुहस्त्वम् आत्मानैयजति मखैस्त्वयि त्रयित्रिधामन् आरब्धे शततमा वाजिमेधयागे स्पर्धालुश्चतमखयेत्य नीचवेषः कृत्वाश्वन्तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवेत् क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वं तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुर्वपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम 18 समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ 19 दशकं प्राचेतसकथानुवर्णनं पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ यतद्रुतौ प्रचेतसो नाम सुचेतससुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तत्पस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसा उपादिशद्भक्ततमस्तव स्तवं स्तवं जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतां समाह भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषा मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहत्यार्त नारदा प्रदर्शितात्मा भवदात्मतां ताय्ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतकेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभुरिष्टाभिरुद्धञ्चितद्युतिः प्रचेतसां तावदयाच्चतामपि त्वमेव कारुण्यभरात्वरानताः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान् तनयां महीरुहां तया रमध्वन् 10 लक्षवत्सरीं
सुतोऽस्तु दक्षो ननु तक्षनाच्च मां प्रयास्यतेऽधि न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् वृथा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान्तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।